श्री विष्णु सहस्रनाम स्तोत्र संपूर्ण। ओम श्री परमात्मने नमः। श्री विष्णु सहस्रनाम स्तोत्रम् यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे नमः। समस्तभूतानादिभूताय भूभृते अनेकरूपरूपाय वैष्णवे प्रभवैष्णवे वैशंपाय उवाच। श्रुत्वा धर्मनस्वेषेण पावनानि च सर्वेशः युधिष्ठिरः शान्तनम् पुनरेवाभयभाषत। युधिष्ठिर उवाच किवेकं दैवेत्यं लोके किं वापेयकं परायणं स्तुवन्तः कं चरणतः प्रार्म्यो युर्मानवा शुभम्। को धर्मः सर्वधर्माणां भवन्तः परमो मतः किं जपन् मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवमतं पुरुषोत्तमं स्तुवन् नाम सहस्रेण पुरुषाः सततोऽस्ति स्थिताः तमेव चर्चयन् नित्यं भक्ता पुरुषामययं ध्यायं स्तुवं नमस्यव्यं यजमानस्तव मे वेच्च अनादिनिधनं विष्णु सर्वलोकं महेश्वरं लोका अध्यक्षं स्तुवं नित्यं सर्वदुःखातिको भवेत्तं ब्रह्मण्यं सर्वधर्मयज्ञ लोकानां कीर्तिवर्धनं लोकनाथ महा अद्भुतं सर्वभूतबहुदुयितम् एष मे सर्वधर्माणां धर्मोऽधिकमतमो मतम् यद्भक्त्या पुण्डरीकाक्षं स्तरवैरचैर्नर्या सदा परमयो महत्तेजः परममयो महत्तपः पद्ममयो महद्ब्रह्मा परमयः परायणं पवित्रानापवित्रं यो मङ्गलामाच मङ्गलं दैवतं देवतानाच भूतानाययो पिता यतः सर्वभूतानि भवन्त्यादियुगागमे यस्मिच्च प्रलयः यान्निति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नामे सहस्रनामे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वः विष्णुवषट्कारो भूतभव्य भवत्प्रभुः भूतकृत भूतभवभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च उक्ताना परमागतिः अव्ययः पुरुषः साक्षी
क्षेत्र यज्ञे अक्षर यवचः योगो योग विधाता नेता प्रधान पुरुषेश्वरः नरसिंहवापु श्रीमान केशवः पुरुषोत्तमः सर्वः शिवस्थानुर्भूतार्निधिर्व्यव्यः संभवो भावनाहो भर्ता प्रभावः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महासवनः अनादिनिधनो दाता विधाता धातुरवुदुत्तमः अप्रेमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुष्यष्टा स्तविष्ठः स्तविवीरो ध्रुवः अग्रः शाश्वतः कृष्णो लोहिताक्ष प्रतर्दनः प्रभूतस्त्रीकगुप्तधाम पवित्रम मंगलपरम ईशान्यः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धनवी मेघावी विक्रमः क्रमः अनुत्तमो दुरादर्शो कृतज्ञः कृतिरात्मवान् सुरेशः शरणशरम विश्वरेता प्रजाभवः अह सवस्तरो व्यालः प्रत्यया सर्वदर्शनः अजेह सर्वेशः सिद्धः सिद्धि सर्वादिरच्युतः वृषा कपिरमेयात्मा सर्वयोगविनिषुतः वसुरवसुमनः सत्यः सामान्यतः स्मितसमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा भूर्विश्वो योनि शुचिर्श्रवः अमृतः शाश्वतास्थाणुर्वरारोहो महातापः सर्वगः सर्वविद्भानुर्विश्वकक्षेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदांगो वेदकविः लोका अध्यक्षो सुरा अध्यक्षो धर्मा अध्यक्षो कृताकृतः चतुर आत्मा चतुर्विवः चतुर्द्रष्ट चतुर्भुजः भार्जिर्नो भोजनः भक्तो सहिष्णुर जगदादिजः अनघो विजयो ज्योतः विश्वयोनि पुनर्वसु उपेन्द्रो वामनः प्रार्शुरमेघः सुचिरुर्जितः अतीन्द्रः संग्रह संगो भृतात्मा नियमो यमः वेद्यो वेद्य सदा योगी विरहा माधवो मधुहा अतीन्द्रियो महामायो महो उत्साहो महोबलः महाबुद्धि महावीर्यो महाशक्तिर्महायित्य अनिर्वेश्यः वपु श्रीमान् मे आत्मा महाद्रिक महेश्वासो महीभूता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दापतिः
तिमिराचिरदमनो हंसा सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभा प्रजापतिः अमृतः सर्वदृक्सिंह सन्धासानिन्द्यमस्थिरम् अजो दुर्मशरमशास्तः श्रुत आत्मा सुरारिः गुरुर्गुरुत्तमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषशस्त्रवी वाचस्पतिरुधाधिरिः अग्रणीर्ग्रामिणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा साक्षः सहस्रपात् अनर्तनो निर्तात्मा अमृतः प्रमर्दनः समर्तको रनिहलो धरणीधरः सुप्रसाद प्रसन्न आत्मा विश्वभृङ्गः सत्कर्ता सत्कृतः साधुर्जन्मो नारायणो नरः संज्ञेय प्रयो आत्मा इष्टः चिष्टकृच्यचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धसाधनः रशाहि वर्षभो विष्णुविकपर्वा विश्वोदर वर्धनो वर्धमानेश्वर विविक्तः श्रुतिसागरः सुबीजो दुरधरो आगमी हेद्रो महद्दो वासुः नेकरूपो बृहद्रूपः इष्टिविशिष्ट प्रकाशनः ओजो तेजस्युदिधरः प्रकाश आत्मा प्रतापनः वृद्धपष्टो अक्षरो मन्त्रस्य चन्द्रभास्करयुति अमृतः शुद्धो भानुः शशबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पावनः पावनो नलः कामः कामकृत्कान्ता कामः कामप्रभत्प्रभुः युगादिकृतयुगाव्रतो नेकमायो महाशनः अदृश्यो व्यक्तरूपेश्वर सहस्रजिदनन्तजितः इष्टो विशिष्ट शिष्टोष्ट शिखण्डी नहुक्षो वर्षः क्रोधः क्रोधकर्तः विश्वबाहुर्महिर्दः अच्युतः प्रतीर्थप्राणप्राणोदो वासवानुजः अपां निधिरधिरनिष्ठामानप्रणात्मद तिष्ठितः स्कन्दः स्कन्दधरो धर्यो वर्धो वायुवहन वासुदेवो बृहन्नुराधिदेवो वन्दरः अशोकस्तारनस्तारः शूरः चौरिर्जर्नेश्वरः अनुकूलः शतावृत्तः पद्मिनीभीषणः पद्मनाभो विन्दाक्षः पद्मगर्भशरीरभूतः हर्विद्धो विद्धात्मा आक्षो गरुडध्वजः तुलो शर्मो भीमः मयोग्य वही हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिजय क्षरो रोहितमार्गो हेतुर्दामोदरः शः हीधरो महाभागो
वेगवामनमिताशनः उद्धवः शोषणो देवः श्रीगर्भः परमेश्वरः करणकारणकर्ता कर्विता गहन गृह व्यवसायो व्यवस्थानः संस्थानः संस्थानदो ध्रुवाः रर्मधि परम स्पष्टतु स्पष्टतु स्पष्टः भेषणः रामो विरामो विराजो मार्गो नयो नयो नय वीरः शक्तिमातम श्रेष्ठो धर्मो धर्म विदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणद प्रणवभूतो हिरण्यगर्भः शत्रुघ्नो व्यापतो वायुर्योध्वज ऋतुः सुदर्शनः कालपरं षष्ठी परिग्रह उग्रः सवन्तरसरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणु प्रणाम बीजम्य व्ययम् अर्थोऽनर्थो महाकेशो महाभोगो महाधनः अनिर्विण्णस्तनविष्टो भूधर्मयूपो महामुखं नक्षत्रनेमिर्नक्षत्रीक्षमः श्यामः समिहनः यज्ञयजो महेयजश्वर क्रतुः सत्रं सदा गतिः सर्वदक्षी विमुक्तमक्तामा सर्वज्ञो ज्ञानमुक्तमम् सुव्रतः सुमुखः सूक्ष्मः सुक्षोघम सुखदः मनोहर जितक्रोधो वीर बाहुर्विदादरनः श्वापनः स्वक्षो व्यापी एकात्मानेककर्मकृत वत्सरो वत्सलो वत्सी नगर्भो धनेश्वर धर्मगुद धर्मकृत्मि सत्कर्म सक्षरम् अविधाता सहस्रसु विधाता कृतलक्षणः गभस्ति नेमि सत्वः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवोशो देवभृदगुरुः उत्तरो गोपपतिर्गोप्ता ज्ञानगम्य पुरातना रीरभूतभूतभोक्ता कपीनदो भूरि दक्षिणः सोमपो अमृतः सोमः पुरजितपुरुषोत्तम विनयोगजय सत्यसन्धो दार्शार्ह सात्वं पतिः जीवो विनयति साक्षाक्षी मुकुन्दो मितविक्रमः अम्बो निधिर आत्मा होदन्ति क्षयोन्नतकः अजो महार्य भावायो जितामित्रः प्रमोदनः आनन्दो नन्दनः सत्यकर्मा त्रिविक्रमः हर्षि कपिलाचार्य कृतज्ञो मयेदोनिपतिः महावीरो गोविन्दा सुशेषनकाङ्कदी यो गभीरो गहनो गुप्तचक्र गदाधर वेधा स्वाङ्गोर्जितः कृष्णो दृढसः सङ्कीचतो वर्णो वर्णो वृक्षा पुष्कराक्षो महामनः भगवान् भागमहानन्दी वनमाली फलायुधिः आदित्यो ज्योति आदित्य हि विष्णुर्गति सत्तम सुनन्दाखण्ड परशुर्
उद्धारणो द्रविणप्रदः त्रिसामासागमः साम निर्वाणं भेजमभीषक न्यासकृच्छम शान्तो निष्ठा शान्तिः परायणं शुभांग शान्तिद स्पृष्टा कुमुद कौलेशाय कोहितो गोपीर्गोपिता वृषभाशो वृषप्रियः अनिर्वृत्ति निरात्मा संक्षिप्ता हेम कृच्चिवा श्रीवास्तवक्षा निवासा श्रीपति श्रीमतावरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीभवभावन श्रीधर श्रीकरः श्रेय श्रीमाल्लोकत्रश्रयाय पक्षशङ्गशतानन्दो नन्दी ज्योतिर्गणेश्वर जिता आत्मा विधात्मा सत्कीर्ति संचय संशय हर्चिस्मान हर्चिता विशुद्ध आत्मा विशोधन विष्णुवर्धन अनिरुद्ध प्रतिरहाथा प्रद्युम्नोमित विक्रमः क्वालिनी इंदन विरह स्वारी सूरजनेश्वर त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिहा कामदेव कामपाल कामी कान्ति कृतागमः अनिर्दिष्णु विष्णु विरोन्नतो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्मविवर्धन ब्रह्मविद ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महारङ्गः महाक्रतुर्महायज्वा महायज्ञो महाहवी शान्तवः शान्तप्रियः पुत्रस्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यकीर्तिर्रामनयः नोजवस्तिर्धरकरो सुररेता वसुप्रदः सुदप्रदो वासुदेवो वसुर्वसुनामा हविः तद्गति संस्कृतिः तत्ता सद्बुद्धि तत्पारायणः सुरसेना यदुश्रेष्ठः निवासा सूयशामून भूतावासो वासुदेवा सर्वासुनीलयोनलः दर्पहा दर्पदो दर्पतो यूर्ध्वोपराजित नकोनेकसवकङ्किनयन्ति दमनोत्तम लोकबन्धु लोकनाथो माधव भक्तवत्सल सुवर्णवर्णो हेमांगो राचन्दनननान्दगन्धि वीरः विषम शिन्नो ताशिरचलश्वरः अमानी मानो मान्यो लोकस्वामी त्रिलोक्य अमेघा मेघा धन्य सत्यमेघाधराधरः तेजो वृद्धो युधिधरः सर्वशस्त्रभृतावरः चतुर्मूर्ति चतुर्बाहु चतुर्विभ्यस्य चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विवेदकपात समावर्तो निर्वत्व आत्मा दुर्जोयो दुर्विक्रत्मा दुर्लभो दुर्मो दुर्गो दुर्वासो दुरारहिहा शिवांगो लोकवासा इंद्रकर्मा महाकर्मा
कर्ता कर्मा कर्ता कमः उद्भव सुन्दरः सुनन्दो रत्ननभा लोचना अर्को वाजसनः शृङ्गी जयन्त्यः सर्वविजयी सुवर्णबिन्दुरक्षोभय पर्वरागीश्वरेश्वरः महारुदो महागर्दो महाभूतो महानिधिः कुमुदः कुन्दर कुमुदपर्जन पर्जनो नील अमृताश्रोत अमृतापुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतासिद्धः शत्रुजीवश्रता पावना सहस्राची सप्तजिः सप्तशेधा सप्तवाहना अमृतः निर्घोण चिरान्तनो भयानक युद्धधारणनाशन